नमो भगवते वासुदेवाय। चतुर्स्कन्धः अथ षष्ठोऽध्यायः। मैत्रेय उवाच। अध देवगणा सर्वे रुद्रानीकैपराजिताः शूलपट्टिशनिस्त्रिंश गदापरिखमुदद्गरैः संच्छिन्न भिन्न सर्वाङ्गा सर्त्विक्सभ्याभयाकुलाः स्वयंभुवे नमस्कृत्य कार्ष्ण्येनैतन्यवेदयन् उपलभ्य पुरैवैतद् भगवानब्जसम्भवः नारायणश्च विश्वात्मा न कस्याध्वरमीयदुः तदा कर्ण्यविभुप्राह तेजीयसि कृदागसि क्षेमाय तत्र सा भूया न प्रयेण बुभूषताम् अधापि यूयं कृतकिद्भिषा भवम् ये बहिर्षो भागभाजं परादुः प्रसादयध्वं परिशुद्धचेतसा क्षिप्रप्रसादं प्रग्रहीतां कृपद्मम् अशांसानज्जीवनमध्यस्य लोकस्य पालकुपितेन यस्मिन् तमाशु देवं प्रियया वहीनं क्षमापयध्वं हृदि विद्धं दुरुक्तैः नाहं न यज्ञो न च यूयमन्ये ये देहभाजो मुनयश्च तत्त्वं विदुप्रमाणं बलवीर्ययो वा यस्यात्मतन्त्रस्य क उपायं विधिस्तेत् स इदमादिश्य सुरानजस्तैः समन्वितपितृभिः सप्रजेशैः ययस्वधिष्ण्या निलयं पुरुषद्विषः कैलासमद्रिप्रवरं प्रियं प्रभोः जन्मौषधिदः प्रोपो मन्द्रयोग सिद्धैर्नरे तदैरैः जुष्टं किन्नरगन्धर्वै अपस्रोभिर्वृतं सदा नानामणिमयै शृङ्गैर्नानाधातुविचित्रितैः नानाद्रुमलता गुल्मैना नामृगगणावृतैः नानामलप्रस्रवत्नैर्ना नाकन्दरसानुभिः रमणं विहरन्दीनां रमणैः सिद्धयोषिताम् मयूरकेघाभिरुतं मदान्ताळिविमूर्छितं प्लावितैरक्तकण्डानां कूजितैश्च पदत्रिणाम् आह्वयं दम्मिवोधस्तैर्द्विजान् कामदुःखैर्द्रुमैः व्रजन्दमिव मादङ्गैर्गृणन्दमिव निर्झरैः मन्दारैः पारिजातैश्च सरलैश्चोपशोभितं तमालैः शालतालैश्च कोविदारासनार्जुनैः चूदैकदम्भैर्नीपैश्च नागपुन्नागचम्बकैः पाडलाशोकबकुलैः कुन्दैकुरबकैरपि स्वर्णार्णच्छतपत्रैश्च वररेणुकजादिभिः कुब्जकैर्मल्लिकाभिश्च माधवीभिश्च मण्डितम् पनसोदुम्बराश्वत्थ प्लक्षण्यगुरोदहिंजुभिः भूर्जैरोषधिभिः पुगै राजपुङ्गैश्च जाम्बुभिः खर्जुरामाम्रातकाम्रादैः प्रीळाय मधुकैरुङ्गदैः द्रुमजादिभिरैन्यश्च राजितं वेणुकीचकैः कुमुदोल्पल्कल्कः शतपत्रवनर्धिभिः नलिनीशुक्कलं कूजत् खगवृन्दोपशोभितं मृगैशाखामृगैः क्रोढैर्मृगेन्द्रैः शल्यकैः गवयै शरभैर्व्याघ्रै रुरुभिर्महिषादधिभिः कर्णान्द्रैकपदाश्वास्यैर्निर्जुष्टं मृगनाभिभिः कदलीषण्डसमृद्ध नलिनीपुलिनश्रियं पर्यस्तं नन्दया सत्याः स्नानपुण्यत्तरोदया विलोक्य भूदेगशगिरिं विबुधा विस्मयं ययुः ददृश्युस्तत्र ते रम्याम् अलकां नाम वैपुरीं वनं सौगन्धिकं चापि यत्र तन्नाम पङ्कजं नन्दाचालकनन्दा च सरितौ बाह्यतः पुरः तीर्थपादपदाम्भोज रजसातीव पावने ययो सुरस्त्रियक्षत्तर्
अवर्युह्य स्वधिष्ण्यदः क्रीडन्ति पुंससिञ्चन्त्यो विगाह्यद्रतिकर्षिताः ययोस्तस्नानविभ्रष्टन् अवकुङ्कुमपिञ्जरं विदृश्य अपि पिबन्ध्यं बप्पाययं दोगजागजीः तारहेम महारत्न विमानशतसङ्कुलां जुष्टां पुण्यजनस्त्रीभिरधाखं सदडिघ्नं हित्वा यक्षेश्वरपुरीं वनं सौगन्धिकं च तत् द्रुमैकामदुर्गैर्द्यं चित्रमाल्यं फलश्चदैः रक्तकण्डकगानीक स्वरमण्डितषट्पदं कलहं सकुलप्रेष्ठ करदण्डजलाशयं वनकुञ्जरसङ्कृष्ट हरिचन्दनवायुनाम् अधिपुण्यजनस्त्रीणां मुहुरुद्मथयन्मनः वैढूर्यकृतः सोपाना वाप्य उल्पलमालिनीः प्राप्ता किं पुरुषैर्दृष्ट्वा त आराधदृष्टुर्वडं स योजनशदोच्छेदः पादो न विडपायतः पर्यकृताचलच्छायो निर्नीडस्तापवर्जितः तस्मिन् महायोगमये मुमुक्षुशरणे सुराः ददृशुः शिवमासीनं त्यक्तामर्षमिवान्दकं सनन्दानाद्यैर्महासिद्धैः शान्तैः संशान्तविग्रहम् उपास्यमानं सख्या च भर्त्रा गुह्यकरक्षसां विद्यातपो योगबद्धम् आस्थितं तमधीश्वरं चरन्दं विश्वसुहृदं वात्सल्यालोकमङ्गलं लिङ्गं च तापसाभीष्टं भस्मदण्डजडाजिनम् अङ्गेन सन्ध्याभ्ररुजा चन्द्रखेलेखां च बिभृतम् उपविष्टं दर्भमय्यां भृस्यां ब्रह्म सनातनं नारदाय प्रवोचन्दं पृच्छते शृण्वतां सतां कृत्वोरौ दक्षिणे सव्यं पादपद्मं च चानुनि बाहुं प्रकोष्ठे अक्षमलान् आसीनं तर्कमुद्रयां तं ब्रह्मनिर्वाणसमाधिमाश्रितं व्युपाश्रितं गिरिशं योगकक्षां सलोकपाला मुनयो मनूनाम् आद्यं मनुं प्राञ्जलय प्रमेणुः सतूपललभ्यागतमात्मयोनिं सुरासुरेशैरविविन्दितां क्रीः उत्थाय चक्रे शिरसाभिवन्दन अर्हतम कस्य यथैव विष्णुः तदा परे सिद्धगणा महिर्षिभिरेवै समन्दादनु लीललोहितं नमस्कृत प्राह शशाङ्कशेखरं कृतप्रणामं प्रहसन्निवात्मभुः ब्रह्म उवाच जाने त्वामीशं विश्वस्य जगदो योनिबीजयोः शक्ते शिवस्य च परं यत्तद्ब्रह्म निरन्तरं त्वमेव भगवन्नेत शिवः शक्त्यो स्वरूपयोः विश्वं सृजसि पास्यसि क्रीडन्नूर्णपडो यथा त्वमेव धार्थकुडाभिपत्तये दक्षेण सूत्रेण ससर्जितास्वरं त्वय्यैव लोक अविसिताश्च सेतवो यान् ब्रह्मणा स श्रद्ध ददे धृतव्रताः त्वं कर्मणा मङ्गलमङ्गलानां कर्तुस्म लोकं तनुजे स्वपरं वा अमङ्गलानां च तमिस्रमुल्बणं विपर्ययकेन तदेव कस्यचित् न्युवै सदां त्वच्चरणार्पितात्मनां भूतेषु सर्वेष्वभिपश्यतां तव भूतानि चात्मन्य पृथक् दिदृक्षतां प्रायेण रोष अभिभवद्यथा पशुं हृदयग्धियः कर्मदृशो दुराशयाः परोदयेनार्पित हृद्रुज अनिशं परान्दुरुक्तैर्विदुदन्त्यरुन्ददो आतान्नां दधीदैव वदान् भवद्विजः यस्मिन् यदा पुष्करनाभमायया दुरन्दया स्पृष्टधियः पृथग्दृशः कुर्वन्ति तत्र ह्यनुकम्बया कृपां ससाधवादैव बलात्कृते क्रमं भवास्तु पुंसः परमस्य मायया दुरन्दया स्पृष्टमधिः समस्तदृक् तया कदात्मा स्वनुकर्म चेतः स्वनुग्रहं कर्तुमिहार्हसि प्रभो कुर्वद्वर्यस्योद्धरणं हतस्य भो त्वया समाप्तस्य मनो प्रजापते न यत्रं भागं तव भागिनो ददुः कुयज्विनो येन मखो निनीयते जीवत्ताद्यज्जमाना अयं प्रबध्येताक्षिणी भगः भृगोश्मश्रूणिरोहन्तु पूष्णो ददाश्च पूर्ववद्
देवानां भग्नगात्राणाम् अद्विजां चायुधाश्मभिः भवदानुग्रहीतानाम् अशुमन्य अस्त्वनातुरम् एष ते रुद्रभाग अस्तु यद्दुच्चिष्ट अध्वरस्य वै यज्ञस्ते रुद्रभागेन कल्पतामद्य यज्ञहन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे रुद्रसान्त्वनं नाम षष्ठ अध्यायः। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते।